स्मित स्मित सुन्दरमुकार नाचो नन्दलाला स्मित स्मित सुन्दरमुकार नाचो नन्दलाला मीराबाई को प्यारा मीराबाई को प्यारा मीराबाई को प्यारा नन्दलाला यदुनन्दला जय वृन्दावन गोविन्दला राधा माधवनन्दला रासविलासानन्दला रासविलासानन्दला स्मित स्मित सुन्दरमुकारविन्द नाचो नन्दलाला मीरा भाई को प्यारा मीरा भाई को प्यारा मीरा भाई को प्यारा नटवरलाल गिरिधर गोपाल जय जय नंद यशोदा के बाल जय जय नंद यशोदा के बाल सार सार सबके सार। राधा रसिकंवर रासविहार राधा रसिकंवर रासविहार धन्य धन्यवृजनाहि धन्यः धन्यवृन्दावन धन्य धन्यः धन्यवृन्दावन धन्य धन्यः गिरिधर गिरिधरघुपा जय जय नन्दय योदा के बाल ஜ ஜ நந்தேஷோதா கே பாய சோதா கே பாய் ஷோதாக்கே பருவாயுபுர சிஹ கிருஷ்ணா நாராயணோபாலுபுர சிஹஹரி கிருஷ்ணா நாராயணோபால முப்பந்த மாதவ முரளி நாராயணோபால முக்குந்த மா மாதவரளி கோபால் நாராயணோபால் ஹரி நாராயணோபால் நாராயணோபால் கோபால் மோகன முரளி தரி நாராயண மோகன முரளிதாரி கோபால் தரிஹரிபால ி நாராயணோனி தாரி முராரி நாராயண கோபாய் குருவாயு புரஸ்ரி கிருஷ்ணா நாராயணோப்பாய முந்த மாதவ முரளி தரி நாராயண கோப்பாய் முக்குந்த மாதவ முரளி தாரி நாராயணாய दशकं तन्नूत्योन् भक्तिन् पिरमे श्रीकृष्णतत्पदोपासनमभयदमं भक्तमित्यादृष्टेर्मद्य स्यादस्य मन्ये व्यवसरति वयं येन सर्वात्मनैव यत्तावत्त्वत्प्रणीता निहभजनविधि नासिदो मोहमार्गे दावन्नप्यावृदाक्ष सकलदिनगुहचेत् देवदेवाखिलात्मन् भूमन् गायेन वाचा मुहुरपि मनसा त्वत्फलप्रेरितात्मा यत्यद्गुर्वे समस्तं तदिह भरदरे त्वय्यसा वर्भयामि त्यात्याभिहस्वभागस्त्वयि निहितमन कर्मवागिन्द्रियार्थ प्राणो विश्वं पुनीदे न तु विमुखमना त्वत्पदा तिप्रवर्यर्नामद्विधियाद्भवति ननुमनः कल्पितं सद्वितीयं तेनैक्याप्यासशीलो हृदयमिहयता शक्त्यभृक्त्या निरन्द्यात् माया वित्ते तस्मिन् पुनरपि न ददा पाधि मायादिनादं तं त्वां भक्त्या महत्या सततमनुभजन् निशबीधिं विह्यां भक्तेरुद्भक्तिवृत्ति तव चरणदुषां सङ्गमेनैव पुंसाम् आसाते पुण्यपाजां श्रिय इव जगति श्रीमदां सङ्गमेन तत्सङ्गो देवभूयान् मम खलु सततं तन्मुगादुन्मिषन्भिः त्वन्माहात्म्यप्रकारे भवति ससुदृढ भक्तिरुत्तोदभा क्षेयो मागेषु भक्ता अधिकबहुमदे जन्मकर्माणि भूयो गायन् क्षेमानि नामान् यपि तत् वयदः प्रतृतं प्रतृदात्मा उद्यथा स कदाचित् गुहसितपिहृदिं कर्जन् प्रगायन् नुन्मादीवप्रणुदयन् न हि गुरुकरुणां लोगबाह्यत्सरेयं भूतान् वेदानि भूतात् अगपभिः सकलं पक्षिमत्स्यान्मरगादीन् मर्त्यान्मित्राणि शत्रूनति त्वन्मयां यान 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 यानि यानमानि त्वत्सेवायाभिषित्ये मम तव कृपया भक्तिदाक्षं विरागः त्वत्त्व स सपुवनपते यत्नभेदं विनैव नो मुख्यं चूदृडात्यैर्ववसरनि भवैस्त्वन्मिलि स्नासयत्वासादत्यशालि निशलभमपि त्वत्पदात् धप्रग्रम्भः इष्टानिष्टेषु दुष्टि व्यसनविरहितो माहि कत्वावबोधात् ोत्स्नाभिस्त्वन्न गेन्तु रदिकसिरिदे आत्मना सञ्जरेयं भूदे त्वेषु त्वदैक्य स्मृतिसमधिगतौ नाधिकारोऽनाशे त्वत्प्रेम त्वत्कमैत्री जटमधिषु कृपा ऋत्सु भूयाद्विवेक्षा हत्यायां वा समसा कुदुगमुरुधर श्रद्धया मे सं सेवी ददाभि कृतमुपलभते भक्तलोकोत्तमत्वम् आवृत्यत्वत्स्वरूपं क्षितिजलमरुदात् आत्मनां विक्षिबन्ति जीवान् भूयिष्ठकर्मावलिवसीन् दुःखजाले क्षिबन्ति त्वन्माया मा विभून्मान् अयि भुवनपते कल्पदे तत्प्रशान्ते त्वत्पादे भक्तिरेवेत् यवदति विभो चित्तयोगी प्रबुद्ध दुःखान्यालोक्यजन्तोष्वलमुदितविवे गोहमाचार्यवर्याल् तप्ता त्वद्रूपदत्वं गुणसरितगदात् त्ववद्भक्तिभूमा मायामे नाम धरित्वा परमसुगमये त्वत्पदे मोदिता हे तस्यायं पूर्वराङ्गः पवनपुरपते नाशयासे क्षयोगान् कुर्वारप्पाचरणम् असदं तन्न कर्मतोडुपूर्यभक्ति वेदे सर्पाणि कर्माणि अफरवरदया वर्णिता निधिभूत्वा दाने त्वय्यर्पितान्येव निषमनुचरन् यानि नैष्कर्म्यमीश मा भूद्वैदे निषित्ते उहचितविमन् कर्मवासां प्रवृत्ते सर्वज्ञेदवाप्तं तदपि कलुभवद् यर्पयेचित्प्रकाशेत् यस्वन्यकर्मयोगस्तवपदनमयस्तत्र सा पीष्टमूर्तिं नृत्यं सत्त्वैकरूपां विशदिहिदिमिति क्वापि वा भावयित्वा निवेत्यै सविरसिदैः शक्तिदो भक्तिभूदैर् नित्यं वर्यां सपर्यां विदधदै विभो त्वत्प्रसादं भजेयं श्रीसूत्रा त्वत्पदादि श्रवणविरहिता आसदां देतयर्हा त्वत्पादासन्दयादान् त्रिचकुलजनुषो हन्दसो साम्यसान्तान् प्रत्यत्तं ते यजन्दो त्वामना कर्णयन्दो वृत्ता विद्याभिजात्यै किं न विततते तादृशं माकृदा मां पापोऽयं कृष्णरामेत्यबिलपदिनिजं गूहितुं तु चरित्रं निर्लजस्यास्य वासा बहुधरगदनि यानि मे ददामि वन्त्यशीलो वचति किल सदा विष्णुमित्तं बुदां स्ते निन्देत्युच्चैर्हसन्धि वहि निहितमधिं स्थातृसं माकृदां तां स्वेदच्चायं कृदे त्वा मुनिपरवपुषां प्रीणयन्दे ततोऽपि त्रेधायां सुवात्यङ्गितमरुणधनुं यज्ञरूपं यजन्ते स्वे वन्दे तन्द्रमार्गै विलसतरिगदं त्वाबरे श्यामलाङ्गं नीलं सङ्गीतनात्यै इहकलिसमये मानुषात् त्वां भजन्दे सोऽयं कालेयकालो जयति मुररिभो यत्र सङ्गीतनात्यै निर्यज्ञैरेव मार्गैः अखिलधनशिरात् त्वत्प्रसादं भजन्दे जादा कृदादा बहिः किलकलौ सम्भवं कामयन्दे तैवा तत्रैव जातान् विषयविषयविहरसैर् माविभो वञ्जयास्मान् भक्ता तावत् क्लौ स्यु त्रिमिलुविदधो भूरिसस्तत्र सोऽस्त्यै कावेरीं ताम्रवर्णी मालाञ्च पुण्यां प्रदिशीं हा मामप्येत भवमपि सविभो किञ्चिदं चत्रसं त्वयि यासाभासैनिबत्य भ्रमयणभगवन् भूरत्वन्निषेशवां दृष्ट्वा धर्मदृहं तं कलिमभकरुणां प्राङ्मही क्षीत्परीक्षीन्धुं व्याकृष्टकर्को विनविनिहितवान् सारवेदी गुणां स त्वत्सेवात्यासु सिद्धे दशदिह न ददा त्वत्परे शैशभीरु यत् प्रागेवलोगा लिपिरबहरदे तत्र शिक्षयहिनं गङ्गा गीतासगायत्री अभिषतुलसिका गोपिका चन्दनं तत् साक्रामाविपूजा परपुरुषतदै एकादशी नामवर्णा वेदान् अष्टापयत् अभिकलसमये त्वत्प्रसादप्रवृत्य क्षिप्रं मुक् क्षिप्रतानीत्य विदुरुषे सेषु धां सज्जयेद ते वर्षीणां पितॄणाम् अभिनपुनरुनिङ्गरो वासभूमन् योऽसौ सर्वात्मनात्मां चरणमुभगद सर्वकृत्यानि हित्वा तस्योद्बन्धं विकर्मान् അഖിമമരുത സിദ്ധസ്ഥിതം തന്മേ പൂത താൻ പവന പുരപദേഭക്തി പ്രണീയാ ഗുരുവായുപ്പ ശരണം ഗുരുവായുരപ്പ തിരുവരുവാണി അപ്പാ ഗുരുവായുരപ്പ തിരുവരുവാണി അപ്പാൻകോവിൽ ീയപ്പാ എങ്കും മുന്താമം എതിലും നീ ഏ ആധാരം എങ്കും മുന്താമം എതിലും നീ ഏ ആധാരം സങ്കൻ മൊഴിയേ സംഗീതം ചരണം ചരണം മുൻപാദം സങ്ങൻ മൊഴിയേ സംഗീതം ജരണം ചരണം മുൻപാദം தருவாய் நீ அப்பா உலகம் என்னும் திரைய ஓடாசையும் சாரதியே உலகம் என்னும் தீரணிய ஓடாசையும் சாரதியே காலம் என்னும் சக்கரமே கையில் சுழலும் அற்புதமே காலம் என்னும் சக்கரமே கையில் சுழலும் அற்புதமே குருவாயூரப்பா திருவருள் தருவாய் நீ அப்பா குருவாயூரப்பா திருவருள் தருவாய் நீ அப்பா